ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ మాత్రే నమ గాయత్రి రామాయణం శ్రీరామ జయ రామ జయ జయ రామ గాయత్రి రామాయణ స్తోత్రం పఠించడం అంటే శ్రీ నారదుల వారిచే వాల్మీకి మహర్షికి చెప్పబడిన శ్రీ రామాయణ పఠనంతో సమానం నామ స్మరణ మాత్రం చేత మన కష్టాలన్నీ తొలగిపోతాయి కోరిన కోరికలు తీరుతాయి సర్వసంపదలు దక్కుతాయి గాయత్రి బీజ మంత్రంతో కూడిన ఈ స్తోత్రాన్ని పఠించడము లేదా వినడం వల్ల సర్వ పాపాలు హరిస్తాయని పెద్దలు చెప్తున్నారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ गायत्री रामायणं तपःस्वाध्यायनिरतं तपस्वी वाग्विदाम्वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं सहत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितः सम्यक् यथेन्द्रो विजयीपुरा विश्वामित्रः स धर्मात्मा श्रुत्वा जनकभाषितं वत्सरामधनुः इति राघवमब्रवीत् तुष्टावास्य तदा वंशं प्रविश्य सविशां पतेः शयनीयं नरेन्द्रस्य तदा व्यतिष्ठता वनवासं हि वासां वासांशाभरणानि च भर्तारमनुगच्छन्तै सीता एश्व ददौ राजा सत्यं च धर्मं च राजा कुलवतां कुलम् राजा माता पिता चैव राजाहितकरो नृणां निरीक्षसमुहूर्तं तु ददर्श भरतो गुरुं उटजे राममासीनं जटावल्कलधारिणं यदि बुद्धिः कृता द्रष्टुमगस्त्यं तं महामुनिम् अद्यैव गमने बुद्धिं रोचयस्व महाशयाः भरसत्स्यार्यपुत्रश्च श्वश्रूणा मम च प्रभो मृगरूपमिदं व्यक्तं विस्मयं जनयिष्यति शीघ्रमितो राम सुग्रीवं तं महाबलं वयस्यं तं कुरुक्षिप्रमितो गत्वाद्य राघव देशकालौ प्रतीक्षस्व क्षममाणः प्रिया प्रिये सुखदुःखसहः काले सुग्रीवववशगो भवा वन्द्यास्थेतु तपः सिद्धस्तापसा वीतकल्मषाः प्रष्टव्याश्चापि सीतायाः प्रवृत्तिं विनयान्वितैः स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजाः हनुमान् मारुतात्मजः धन्यादेवाः सगन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति एनाथं रामं राजीवलोचनं मङ्गलाभिमुखी तस्य सा तदा उपतस्थे विशालाक्षी प्रयताहव्यवाहनं हितं महाथं मृदुहेतुसंहितं व्यतीतकालायति सम्प्रतिक्षमं निशम्यतद्वाक्यमुपस्थितज्वरः प्रसङ्गवानुत्तरमेतदब्रवीत् धर्मात्मा रक्षसां श्रेष्ठः सम्प्राप्तोऽयं विभीषणः लङ्कैश्वर्यं ध्रुवं श्रीमानयं प्राप्नोत्यकण्टकं यो वज्रपाता शनिसन्निपातान्न चक्षुभेनापि चचालराजा स रामबाणाभिहतो भृशार्तः च ममोच वीरः यस्य विक्रममासाद्य राक्षसानिधनं गताः तं मन्ये राघवं वीरं नारायणमनामयं न ते ददृशिरे रामं दहन्तमरिवाहिनी मोहिताः परमास्त्रेण गान्धर्वेण महात्मना देवताभ्यश्च ब्राह्मण्येभ्यश्च मैथिली चलनात् पर्वतेन्द्रस्य गणादेवाश्च कम्पिताः चचालपार्वती चापि तदा श्लिष्टा महेश्वरं दाराः पुत्राः पुरं राष्ट्रं भोगाच्छादनभाजनं सर्वमेवा विभक्तं नो भविष्यति हरीश्वरा यामेव रात्रिं शत्रुघ्नः पर्णशालां समाविशत् तामेव रात्रिं सीतापी प्रसूतादारकद्वयम् इदं रामायणं कृष्णं गायत्रीबीजसंयुतं त्रिसन्ध्यं यः पठे नित्यं सर्वपापैः प्रमुच्यते इति श्रीगायत्रीरामायणं यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवानारायण नमोऽस्तु ते सर्वं श्रीकृष्णार्पणमस्ति